प्रधानमंत्री नरेंद्र मोदी अद्य देशस्य RRTS इत्यस्य अर्थात् प्रथमायाः क्षेत्रगत द्रुतगामी पारगमन व्यवस्थायाः उद्घाटनं कुर्यात्। गाजियाबादनगरे जनसभाम् अपि सम्बोधयेत् प्रधानमन्त्री। एतत्समेत्य प्रधानमन्त्री बेंगलुरु मेट्रो इत्यस्य पूर्वपश्चिमवीथ्याः भागद्वयमपि राष्ट्राय समर्पयेत्। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः बिहारयात्रायाः अद्य तृतीयम् अन्तिमं च दिनम्। राष्ट्रपतिः अद्य गयास्थे दक्षिणवर्ति बिहारस्य केन्द्रीयविश्वविद्यालयस्य तृतीये दीक्षान्तसमारोहे सहभागितां समाचरेत्। मिजोरम छत्तीसगढ़ विधानसभा निर्वाचनस्य प्रथमचरणाय नामाङ्कनपञ्जीकरणार्थम् अद्य अन्तिमं दिनम्। मिजोरम विधानसभायाः सर्वेषु 40 आसनेषु अथ छत्तीसगढ़स्य 90 विंशत्यासनेषु नवंबर मासस्य 7 दिनाङ्के भवेत् मतदानम्। संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः जो बाइडेन् इत्येषः स्वनागरिकान् सम्बोधितवान्। इस्राएल यूक्रेन देशाभ्याम् आर्थिकसाहाय्यस्य निरन्तरतायां बलं तेन प्रदत्तम्। पैलेस्टाइन देशं प्रति संयुक्तराज्यामेरिकीयं समर्थनमपि पुनः तेन उक्तम्। हमास इत्येषाम् आक्रमणानाम् इस्राएल प्रतिकारक्रमे संयुक्तराष्ट्रप्रमुखः पुनः गाजा क्षेत्रे विनावरोधं मानवसहायता प्रापणाय आहूतवान्। आवश्यक वस्तुसमन्वितानि ट्रक यानादीनि अधुना अपि मिश्रसीमायां स्थितानि सन्ति। अथ क्रीडावार्तासु अद्य एकदिवसीय विश्वचषक प्रतियोगितायाम् ऑस्ट्रेलिया पाकिस्तान दलयोः मध्ये भवेत् स्पर्धा। तावत् भारतेन ह्यः क्रमशः चतुर्थः विजयः पञ्जीकृतः। विराट कोहली समर्जित शतधावनाङ्क साहाय्येन भारतीयदलेन बांग्लादेशः 7 स्तोभैः पराजितः। प्रधानमन्त्री मोदी अपि भारतीयं दलम् अभिनन्दितवान्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेंद्र मोदी अद्य देशस्य RRTS इत्यस्य अर्थात् प्रथमायाः क्षेत्रगत द्रुतगामी पारगमन व्यवस्थायाः उद्घाटनं कुर्यात्। प्रधानमन्त्री उत्तरप्रदेशस्य साहिबाबाद रैपिडेक्स स्थानके दिल्ली गाजियाबाद मेरठ क्षेत्रगत द्रुतगामी पारगमन व्यवस्थायाः वीथ्याः प्राथमिकता खण्डमपि उद्घाटयेत्। सः भारते क्षेत्रगत द्रुतगामी पारगमन व्यवस्थायाः आरम्भस्य प्रतीकरूपेण साहिबाबादं दुहाई डिपो इत्येतस्मात् स्थानकात् संयोजकं रैपिडेक्स रेलयानमपि हरितध्वजप्रदर्शनपुरस्सरं प्रवर्तयेत्। प्रधानमन्त्री साहिबाबादनगरे आयोज्यमानस्य कार्यक्रमविशेषस्य अध्यक्षतामपि कुर्यात्, यत्र सः देशे क्षेत्रगत द्रुतगामी पारगमन व्यवस्थायाः प्रवर्तनम् उद्दिश्य जनान् सम्बोधयेत्। वस्तुतः प्रथमायाः क्षेत्रगत द्रुतगामी पारगमन व्यवस्थायाः विकासेन आर्थिकक्रियाकलापाः वर्धेरन् इति अनुमीयते। एतया वस्तुतः आजीविकायाः, शिक्षायाः, स्वास्थ्यसेवायाः च अवसराणाम् अधिकाधिकोत्पादनं सम्भवेत्। सहैव वायुप्रदूषणस्तरे अपि महती न्यूनता आपादयिष्यते। एतत्समेत्य प्रधानमन्त्री बेंगलुरु मेट्रो इत्यस्य पूर्वपश्चिमवीथ्याः भागद्वयमपि राष्ट्राय अद्यैव समर्पयेत्। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः बिहारयात्रायाः अद्य तृतीयम् अन्तिमं च दिनम् अस्ति। राष्ट्रपतिः अद्य गयास्थे दक्षिणवर्ति बिहारस्य केन्द्रीयविश्वविद्यालयस्य तृतीये दीक्षान्तसमारोहे सहभागितां समाचरेत्। इतः पूर्वं गतदिने राष्ट्रपतिवर्या आधुनिकपारम्परिकचिकित्सापद्धतीनां समावेशनेन जनेभ्यः समग्रस्वास्थ्यसौविध्यस्य प्रापणार्थं बलं प्रदत्तवती। पटनास्थितस्य अखिल भारतीयायुर्विज्ञानसंस्थानस्य एम्स इत्येतस्य प्रथमं दीक्षान्तसमारोहं सम्बोधयन्ती राष्ट्रपतिवर्या उक्तवती यत् आयुर्वेद, योग, यूनानी, सिद्धासन्निभानां समेषां पारम्परिकचिकित्सापद्धतीनां समावेशनं समयापेक्षम् अस्ति इति। अथ अखिल भारतीयायुर्विज्ञानसंस्थानम् एतस्मिन् क्षेत्रे महत्त्वपूर्णां भूमिकां निभालयति। चिकित्सानुसंधान क्षेत्रे अनेके अभिलेखाः
स्थापिताः सन्ति। अत्रान्तरे राष्ट्रपतिना चिकित्सा संस्थानानि मानसिकस्वास्थ्यसम्बद्धानां रोगाणाम् उपचाराय प्रणाल्याः विकसनार्थमपि कथितम्। राष्ट्रपतिपदासीना मुर्मुवर्या तत्र कथितवती यत् अखिलभारतीय आयुर्विज्ञानसंस्थाने प्रशिक्षिताः उपाधिभूषिताः सक्षमचिकित्सकाः देशाय अतीव महत्वपूर्णाः सन्ति इति। ये संस्थान अत्यंत सक्षम डॉक्टर्स तैयार कर रहा है। हमारे देश की बड़ी आबादी की स्वास्थ्य सुविधा जरूरतों को पूरा करने के लिए सक्षम डॉक्टर्स और नर्सेस की बहुत अधिक संख्या की जरूरत होती है। यहाँ से उपाधि प्राप्त करके स्वास्थ्य सेवा के क्षेत्र में कदम रखने वाले आप सब डॉक्टर्स और नर्सेस हमारे देश के एसेट्स हैं। आपके ऊपर देशवासियों को स्वस्थ करने की बड़ी जिम्मेदारी है। छत्तीसगढ़ विधानसभा निर्वाचनस्य प्रथमचरणाय नामाङ्कन पञ्जीकरणार्थम् अद्य अन्तिमं दिनम् अस्ति। छत्तीसगढ़स्य 90 आसनेषु 20 आसनेषु नवम्बर मासस्य 7 दिनाङ्के मतदानं भवेत्। तावत् राज्ये विधानसभा निर्वाचनक्षेत्रेभ्यः पञ्जीकृतानां नामाङ्कनपत्राणाम् अन्वीक्षणं श्वः अर्थात् अक्टोबर् मासस्य 21 दिनाङ्के समाचरितं स्यात्। तदनु 13 दिनाङ्के नाम प्रत्यावर्तनं सुनिश्चितम् अस्ति। तत्रैव छत्तीसगढ़स्य अवशिष्टेषु 70 आसनेषु द्वितीयचरणात्मकमतदानाय अथ मध्यप्रदेशस्य सर्वेषु 63 आसनेषु आयोजयिष्यमाणेभ्यः विधानसभा निर्वाचनेभ्यः नामाङ्कनपत्रप्रपूरणस्य प्रक्रिया अधिसूचनायाः अनन्तरं श्वः प्रभृति अर्थात् 21 दिनाङ्कतः समारभेत इति सम्भाव्यते। मिजोरम विधानसभा निर्वाचनस्य प्रथमचरणाय नामाङ्कन पञ्जीकरणार्थम् अद्य अन्तिमं दिनम् अस्ति। मिजोरम विधानसभायाः सर्वेषु 40 आसनेषु नवम्बर मासस्य 7 दिनाङ्के मतदानं भवेत्। तावत् राज्ये विधानसभा निर्वाचनक्षेत्रेभ्यः पञ्जीकृतानां नामाङ्कनपत्राणाम् अन्वीक्षणं श्वः अर्थात् अक्टोबर् मासस्य 21 दिनाङ्के समाचरितं स्यात्। तदनु 13 दिनाङ्के नाम प्रत्यावर्तनं सुनिश्चितं भवेत्। अधुना अल्पविरामस्य कालः। अल्पविरामानन्तरं झटिति मिलामः। मैं क्या जी सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। तुम्हें पता है इन्वेस्टर्स के लिए एक इन्वेस्टर प्रोटेक्शन फंड होता है IPF, लेकिन अगर तुम्हारा ट्रेड एक्सचेंज पर एग्जीक्यूट नहीं हुआ या फिर कोई गारंटीड रिटर्न्स वाली स्कीम है तो ये IPF आपकी मदद नहीं कर सकता है। और अगर आपका ब्रोकर ही डिफॉल्टर बन जाए तो फिर IPF आपको कॉम्पेंसेशन दिला सकता है। कहां से सीखा? NSE की साइट पर। समझ कर इन्वेस्ट कर। स्वागतं समेषां वार्ताप्रसारणे। कांग्रेस दलेन आगामि मध्यप्रदेश विधानसभा निर्वाचनेभ्यः 85 प्रत्याशिनां द्वितीया सूची प्रकाशिता। PC शर्मा इत्यसौ भोपालस्य दक्षिण-पश्चिम विधानसभासनात् दलस्य प्रत्याशित्वेन घोषितः। तत्रैव अभिषेक चौकसे चिंटू इत्यसौ जबलपुर कैंट स्थले निर्वाचनप्रत्याशित्वेन निर्धारितः। दिनेश गुर्जर इत्यसौ मुरैना विधानसभा क्षेत्रे स्पर्धिष्यते। दलेन प्रथमसूच्यां घोषिताः 3 प्रत्याशिनः वस्तुतः परिवर्तिताः। तत्रैव तेलंगानाराज्ये निर्वाचनप्रचारः सवेगं जायमानः अस्ति। सर्वेषां राजनीतिकदलानां नेतारः प्रचारे संलग्नाः दरीदृश्यन्ते। अत्रैव क्रमे तेलंगानायात्रारतः कांग्रेस नेता राहुल गान्धी अद्य आर्मूर् निजामाबाद जनपदयोः यात्रां कुर्यात्। ततः च सः बोधन निर्वाचनक्षेत्रे खातिक्षेत्रगतान् प्रवासी श्रमिकान् सम्मेलेत्। ततः अनन्तरं राहुल गान्धी निजाम शुगर फैक्ट्री इत्येतन् निर्माणशालां गच्छेत्। ततः बोधनतः आर्मूर स्थलं यावत् 50 किलोमीटर मितात्मिक सुदीर्घां बसयात्राम् असौ समाचरेत्। तत्र आर्मूर स्थले सः हरिद्रेक्षु उत्पादकैः कृषकैः समं संवादं साधयेत्। अनन्तरम् असौ एकां जनसभामपि सम्बोधयेत्। तत्रैव राहुल गान्धी आर्मूरतः निजामाबादं यावत् 25 किलोमीटर मितात्मिकीं बसयात्रां कुर्यात्। सायं च निजामाबादे राहुल गान्धेः पदयात्रया सममेव तेलंगाना यात्रावसानं भवेत्।
संयुक्तराज्यामेरिकीयः राष्ट्रपतिः जो बाइडेन् इत्येषः स्वनागरिकान् सम्बोधितवान्। असौ इस्रायेल् यूक्रेन् देशाभ्याम् आर्थिकसाहाय्यस्य निरन्तरतायां बलं दत्तवान्। अत्रान्तरे पैलेस्टाइन् देशं प्रति संयुक्तराज्यामेरिकीयं समर्थनमपि तेनाम्रेडितं। तेन पुनः उक्तं यत् अन्येषां जनानाम् इव अहमपि पैलेस्टाइन् वासिनः जीवनहानिं श्रुत्वा दुःखितः अस्मि। अत्र गाजास्थलस्थे चिकित्सालये आक्रमणम् अपि समाहितम् अस्ति। वयं निर्दुष्ट पैलेस्टाइन् वासिनां मानवतापरकं विचारं जानीमः। ते तु केवलं शान्तिमेव समीहमानाः वस्तुतः। प्रधानमन्त्री नरेन्द्र मोदी पैलेस्टाइन् राष्ट्रपतिना महमूद अब्बास् इत्येतेन समं दूरभाषेण उक्तवान्। प्रधानमन्त्री मोदी सामाजिकसन्देशपटले एक्स इत्यत्र प्रकाशिते स्वीयसन्देशे लिखितवान् यत् पैलेस्टाइन् प्राधिकरणस्य राष्ट्रपतिना महामहिम महमूद अब्बास् इत्येतेन समम् अहं दूरभाषं कृतवान्। गाजास्थलस्य अल् अहरी इति चिकित्सालये नागरिकाणां मृत्युमालक्ष्य स्वीयसंवेदनाः व्यक्तवान्। वयं पैलेस्टाइन् वासिनां कृते मानवीयसहायतां यथावस्थमेव प्रेषयिष्यामः। आवां क्षेत्रे आतङ्कवाद हिंसा जनितस्थितिं सुरक्षास्थितिं चालक्ष्य चिन्तां संविभाजितवन्तः इति। भारतीयान्तरिक्षानुसन्धानसङ्घटनेन गगनयानाभियानस्य अन्तर्गतम् अक्टोबर् मासस्य 21 दिनाङ्के प्रथमस्य परीक्षणयानस्य उड्डयनं श्रीहरिकोटातः प्रवर्तयिष्यते। TVD-1 इत्याख्यं हि परीक्षणयानपरम् उड्डयनम् अक्टोबर् मासस्य 21 दिनाङ्के प्रातः 7:30 वादने इस्रो इत्यस्य अर्थात् भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य आधिकारिके फेस्बुक् पटले, यूट्यूब् वाहिन्यां, दूरदर्शनादिषु च साक्षात् प्रसारयिष्यते। एतस्मिन् विषये इस्रो इत्येतेन सङ्घटनेन सामाजिकान्तर्जालपटले एक्स इत्यत्र विज्ञापितम्। अन्ताराष्ट्रिय क्रिकेट् परिषदः विश्वचषकप्रतियोगितायां ह्यः भारत-बाङ्ग्लादेशयोः मध्ये क्रीडिते द्वन्द्वे भारतीयदलेन 7 स्तोभरक्षापुरस्सरं बाङ्ग्लादेशदलं पराजितम्। पूर्वं क्रीडता बाङ्ग्लादेशेन 55,200 धावनाङ्काः समर्जिताः आसन्। भारतेन विजयाय लक्ष्यम् अनुसृत्य 61,200 धावनाङ्काः एव अर्जिताः। स्पर्धापुरुष विराट् कोहली 3,100 विधाय लक्ष्यनिर्धारणं न्यूनायितवान्। एवं विश्वचषकप्रतियोगितायाम् एतस्यां भारतम् अनारतं विजयरथे अस्ति समारूढमेव। अद्य शारदीयनवरात्रस्य 6ठं दिनमस्ति। सम्पूर्णे अपि देशे मातुः दुर्गायाः षष्ठस्वरूपायाः कात्यायनी इत्येतस्याः पूजनं विधीयते। ऋषिकात्यायनस्य पुत्री आसीत् सा, अतः एतस्याः नाम कात्यायनी इति सञ्जातम्। मन्दिरेषु गृहेषु च मातुः एतत् रूपं विशेषतया पूज्यमानमस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।